हनुमद्रक्षास्तोत्रम् वामे करे वैरिविधं वहन्तं शैलं परिशृङ्खलहारटङ्कं दधानमच्चच्च वियज्ञसूत्रं भजेज्ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलद्विषापाटली कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्तमहाकृच्छ्रदशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुनशकः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयो भवेत् उल्लङ्घ्य सिन्धो सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखां भोजं हरिं भजे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतावरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि इति श्रीमद्धर्मद्रक्षास्तोत्रं सम्पूर्णम्।